अथ 17 सर्गः। ततः शरेणाभिहतो रामेण रणकर्कशः पपात सहसा वाली निकृत्त इव पादपः। स भूमौ न्यस्त सर्वाङ्गस्तप्त काञ्चनभूषणः अपतद्देवराजस्य मुक्तरश्मिरिव ध्वजः। अस्मिन्निपतिते भूमौ हर्यवृक्षाणाङ्गणेश्वरे नष्टचन्द्रमिव व्योमनव्यराजतमेदिनी। भूमौ निपतितस्यापि तस्य देहम् महात्मनः न श्रीर्जहाति न प्राणा न तेजो न पराक्रमः। शक्रदत्तावरामाला काञ्चनी रत्नभूषिता दधार हरिमुख्यस्य प्राणांस्तेजश्रियम् च सा। सतया मालया वीरो हैमया हरियूथपः सन्ध्यानुगतपर्यन्तः पयोधर इवाभवत्। तस्य माला च देहश्च मर्मघाती च यः शरः त्रिधेव रचिता लक्ष्मीः पतितस्यापि शोभते। तदस्त्रम् तस्य वीरस्य स्वर्गमार्गप्रभावनम् रामबाणासनक्षिप्तमावहत्परमाम् गतिम्। तम् तथा पतितम् सङ्ख्ये गतार्चिषमिवानलम् ययातिमिव पुण्याम् ते देवलोकादिहच्युतम्। आदित्यमिव कालेन युगान्ते भुवि पातितम् महेन्द्रमिव दुर्धर्षमुपेन्द्रमिव दुःसहम्। महेन्द्रपुत्रम् पतितम् वालिनम् हेममालिनम् व्यूढोरस्कम् महाबाहुम् दीप्तास्यम् हरिलोचनम्। लक्ष्मणानुचरो रामो ददर्शोपससर्प च तम् तथा पतितम् वीरम् गतार्चिषमिवानलम्। बहुमान्य च तम् वीरम् वीक्षमाणम् शनैरिव उपयातौ महावीर्यौ भ्रातरौ रामलक्ष्मणौ। तम् दृष्ट्वा राघवम् वाली लक्ष्मणम् च महाबलम् अब्रवीत् परुषम् वाक्यम् प्रश्रितम् धर्मसंहितम्। स भूमावल्पतेजोऽसुर्निहतो नष्टचेतनः अर्थसंहितया वाचा गर्वितम् रणगर्वितम्। त्वम् नराधिपतेः पुत्रः प्रथितः प्रियदर्शनः पराङ्मुखवधम् कृत्वा कोऽत्र प्राप्तस्त्वया गुणः। यदहम् युद्धसंरब्धस्त्वत्कृते निधनम् गतः कुलीनः सत्त्वसम्पन्नस्तेजस्वी चरितव्रतः। रामः करुणवेदी च प्रजानाम् च हिते रतः। सानुक्रोशो महोत्साहः समयज्ञो दृढव्रतः। इत्येतत्सर्वभूतानि कथयन्ति यशो भुवि दमः शमः क्षमा धर्मो धृतिः सत्यम् पराक्रमः। पार्थिवाणाम् गुणा राजन् दण्डश्चाप्यपकारिषु तान् गुणान् सम्प्रधार्याहमग्र्यम् चाभिजनम् तव। तारया प्रतिषिद्धः सन् सुग्रीवेण समागतः न मामन्येन संरब्धम् प्रमत्तम् वेद्धुमर्हसि इति मे बुद्धिरुत्पन्ना बभूवादर्शने तव। स त्वाम् विनिहतात्मानम् धर्मध्वजमधार्मिकम् जाने पापसमाचारम् तृणैः कूपमिवावृतम्। सताम् वेषधरम् पापम् प्रच्छन्नमिव पावकम् नाहम् त्वामभिजानामि धर्मच्छद्माभिसंवृतम्। विषये वा पुरे वा ते यदा पापम् करोम्यहम् न च त्वामवजानेऽहम् कस्मात्तम् हंस्य किल्बिषम्। फलमूलाशनम् नित्यम् वानरम् वनगोचरम् मामिहा प्रतियुध्यन्तमन्येन च समागतम्। त्वम् नराधिपतेः पुत्रः प्रतीतः प्रियदर्शनः लिङ्गमप्यस्ति ते राजन् दृश्यते धर्मसंहितम्। कः क्षत्रियकुले जातः श्रुतवान्नष्टसंशयः धर्मलिङ्गप्रतिच्छन्नः क्रूरम् कर्म समाचरेत्। त्वम् राघवकुले जातो धर्मवानिति विश्रुतः अभव्यो भव्यरूपेण किमर्थम् परिधावसे। सामदानम् क्षमा धर्मः सत्यम् धृतिपराक्रमौ पार्थिवानाम् गुणा राजन् दण्डश्चाप्यपकारिषु। वयम् वनचरा राममृगामूलफलाशिनः एषा प्रकृतिरस्माकम् पुरुषस्त्वम् नरेश्वर। भूमिर्हिरण्यम् रूपम् च विग्रहे कारणानि च
तत्र कस्ते वने लोभो मदीयेषु फलेषु वा नयश्च विनयश्चोभौ निग्रहानुग्रहावपि राजवृत्तिरसङ्कीर्णा न नृपाः कामवृत्तयः त्वम् तु कामप्रधानश्च कोपनश्चानवस्थितः राजवृत्तेषु सङ्कीर्णः शरासनपरायणः न तेऽस्त्यपचितिर्धर्मेणार्थे बुद्धिरवस्थिता इन्द्रियैः कामवृत्तः सङ्कृष्यसे मनुजेश्वर हत्वा बाणेन काकुत्स्थमामिहानपराधिनम् किम् वक्ष्यसि सताम् मध्ये कर्म कृत्वा जुगुप्सितम् राजः ब्रह्मः गोघ्रश्चोरः प्राणिवधे रतः नास्तिकः परिवेत्ता च सर्वे निरयगामिनः सूचकश्च कदर्यश्च मित्रघ्नो गुरुतल्पगः लोकम् पापात्मनामेते गच्छन्ते नात्र संशयः अधार्यम् चर्म मे सद्भिरोमाण्यस्थि च वर्जितम् अभक्ष्याणि च मांसानि त्वद्विधैर्धर्मचारिभिः पञ्च नखा भक्ष्या ब्रह्मक्षत्रेण राघव शल्यकश्वाविधो गोधा शशः कूर्मश्च पञ्चमः चर्म चास्थि च मे राम न स्पृशन्ति मनीषिणः अभक्ष्याणि च मांसानि सोऽहम् पञ्चनखो हतः तारया वाक्यमुक्तोऽहम् सत्यम् सर्वज्ञया हितम् तदतिक्रम्य मोहेन कालस्य वशमागतः त्वया नाथेन काकुत्स्थन स नाथा वसुन्धरा प्रमदाशीलसम्पूर्णा पत्येव च विधर्मणा शठो नैकृतिकः क्षुद्रो मिथ्या प्रश्रितमानसः कथम् दशरथेन त्वम् जातः पापो महात्मना छिन्नचारित्र्यकक्ष्येण सताम् धर्मातिवर्तिना त्यक्तधर्माङ्कुशेनाहम् निहतो रामहस्तिना अशुभम् चाप्ययुक्तम् च सताम् चैव विगर्हितम् वक्षसे चेदुषम् कृत्वा सद्भिः सह समागतः उदासीनेषु योऽस्मासु विक्रमोऽयम् प्रकाशितः अपकारिषु ते राम नैवम् पश्यामि विक्रमम् दृश्यमानस्तु युध्येथा मया युधि नृपात्मजा अद्य वैवस्वतम् देवम् पश्येस्त्वम् निहतो मया त्वया दृश्येन तुरणे निहतोऽहम् दुरासदः प्रसुप्तः पन्नगेनैव नरः पापवशम् गतः सुग्रीवप्रियकामेन यदहम् निहतस्त्वया मामेव यदि पूर्वम् त्वमेतदर्थमचोदयः मैथिलीमहमेकाह्ना तव चानीतवान् भवेः राक्षसम् च दुरात्मानम् तव भार्यापहारिणम् कण्ठे बद्ध्वा प्रदद्यान्ते निहतम् रावणम् रणे न्यस्ताम् सागरतो ये वा पाताले वापि मैथिलीम् आनयेयम् तवादेशाच्छ्वेतामश्वतरीमिव युक्तम् यत्प्राप्नुयाद्राज्यम् सुग्रीवः स्वर्गते मयि अयुक्तम् यदधर्मेण त्वयाहम् निहतोरणे काममेवम् विधो लोकः कालेन विनियुज्यते क्षमम् चेद्भवता प्राप्तमुत्तरम् साधु चिन्त्यता इत्येवमुक्त्वा परिशुष्कवक्त्रः शराभिघाताद्व्यथितो महात्मा समीक्ष्य रामम् रविसन्निकाशम् तूष्णीम् बभौ वानरराजसूनुः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 17 सर्गः।